सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमं दशकं तृतीयः श्लोकः। अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः। पदच्छेदः। अस्मादृशां पुनः अहर्मुखकृत्यतुल्यां सृष्टिं करोति अनुदिनं सः भवत्प्रसादात् प्राक् ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमा अस्ति तदा अपि सृष्टिः। अन्वयः। सः पुनः भवत्प्रसादात् अनुदिनम् अस्मादृशाम् अहर्मुखकृत्यतुल्यां सृष्टिं करोति। प्राक् ब्राह्मकल्पजनुषां च परायुषां तु तदा अपि सुप्तप्रबोधनसमा सृष्टिः अस्ति। सः ब्रह्मा पुनः भवत्प्रसादात् अनुदिनम् अस्मादृशाम् अहर्मुखकृत्यतुल्यां सृष्टिं करोति। सः ब्रह्मा सः सृष्टिं करोति। कस्मात् कदा कीदृशीं सृष्टिं करोति? सः पुनः भवत्प्रसादात्। पुनः तु अर्थे भवत्प्रसादात् भवतः प्रसादात् भगवतः विष्णोः अनुग्रहात्। भगवत्प्रसादः निमित्तकारणम् इति बोध्यम्। सर्वत्र सर्वस्यापि प्रवृत्तौ अवश्यं भगवतः अनुग्रहापेक्षितत्वात्। यत्किमपि कर्तुं भगवतः अनुग्रहः अपेक्ष्यते। ब्रह्मापि भवत्प्रसादात् अनुदिनं दिने दिने दीप्सायाम् अव्ययम् अव्ययीभावसमासः अनुदिनम् अस्मादृशाम् अहर्मुखकृत्यतुल्यां सृष्टिं करोति। अस्मादृशाम् अस्मद्विधानाम् अस्मत्सदृशां जनानाम् अहर्मुखकृत्यतुल्याम् अहर्मुखम् अहनः मुखं प्रभातं तत्र यानि कृत्यानि तैः तुल्यम्। दिनारम्भे यानि कृत्यानि स्नानादीनि अवश्यकर्तव्यानि तत्सदृशीं शौच आचमन प्राणायाम सन्ध्यावन्दन जप होमादीनि अनुदिनम् अनुष्ठेयानि कर्माणि तत्तुल्यां सृष्टिं करोति। सृष्टिकर्म लोकसृष्टिकर्म करोति विदधाति। वयं प्रातः उत्थाय यथा स्नानादीनि कार्याणि कुर्मः तथा ब्रह्मा प्रातः उत्थाय सृष्टिं करोति इत्यर्थः। गीतायामपि अष्टमे अध्याये एतेषां विषयाणां प्रतिपादनमस्ति। सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते अहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैव अव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे अवशः पार्थ प्रभवत्यहरागमे इति। कल्पावसाने परायुषां मार्कण्डेयादीनामपि नाशः भवति वा इति चेत् यद्यपि ते अपि ब्रह्मणि प्रलीयन्ते तथापि कश्चित् विशेषोऽस्ति इति उच्यते। कः विशेषः? परायुषां तु सुप्तप्रबोधनसमा सृष्टिः अस्ति। प्राक् पूर्वे ब्राह्मे कल्पे ब्राह्मकल्पजनुषां च परायुषां ब्रह्मसम्बन्धी यः कल्पः
तत्र जनुः जन्म जननं येषां तेषां ब्राह्मकल्पजनुषां ब्रह्मसम्बन्धिनि कल्पे दिने जातानां जनुः जनुः शब्दः जनुर्जननजन्मानि जनिरुत्पत्तिरुद्भवः इति अमरकोशे नामानि ब्राह्मकल्पजनुषां च चकारः वाक्यालङ्कारे परायुषां तु परम् आयुः येषां तेषाम् अतिचिरकालजीविनां मार्कण्डेयादीनां तु तु शब्दः अयं विशेषे चिरञ्जीविनां तु तदापि तस्मिन् कालेऽपि नैमित्तिकप्रलयावसानेऽपि कल्पारम्भेऽपि ब्रह्मणः दिनारम्भे सुप्तप्रबोधनसमा सृष्टिः अस्ति सुप्तस्य प्रबोधनं तेन समा स्वापप्रबोधतुल्या सुप्तस्य निद्रामुपगतस्य पुनः यत् प्रबोधनं तेन समा सदृशी सृष्टिः सृष्टिकर्म सृष्टिक्रिया अस्ति इति प्राक्कल्प विषयानुस्मरणं तेषां परायुषाम् अस्ति अतः उच्यते सुप्तप्रबोधनतुल्या सृष्टिः इति अस्मादृशां तु तदभावः अस्माकं पूर्वकल्पस्मरणं नास्ति ब्रह्मा पुनः भगवतो विष्णोः अनुग्रहेण प्रतिदिनम् अस्मद्विधानां दिनारम्भे यानि कृत्यानि स्नानादीनि अवश्यकर्तव्यानि सन्ति तत्सदृशीं सृष्टिं करोति पुरा ब्राह्मे कल्पे जातानाम् अतिचिरायुषां मार्कण्डेयादीनां विषये तु कल्पारम्भे निद्राम् उपगतस्य प्रबोधनसदृशी सृष्टिर्भवति इति विशेषः पुनः श्लोकं पठामः अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 हरिः ओं श्रीगुरुभ्यो नमः हरिः ओं धन्यवादः